ॐ रां ह्रीं रौं सः सूर्याय नमः। आज आप दिव्य सूर्य पंजर कवच श्रवण करने वाले हैं। भगवान सूर्य देव का यह कवच विशेष माना जाता है। नकारात्मक शक्तियों का प्रकोप हो, चाहे भूत प्रेत का प्रकोप हो, शत्रु बाधा हो, यह ग्रह बाधा से पीड़ित हो, हर प्रकार की बाधा को यह कवच शांत करता है। सूर्य भगवान का यह कवच नित्य प्रतिदिन सुबह सुबह श्रवण करने का हमें प्रयास करना चाहिए। यदि हम नित्य प्रतिदिन इस कवच को श्रवण करना शुरू करते हैं तो हमारे जीवन में उजेला फैलता है, हर तरह की नकारात्मक ऊर्जा, दारिद्रता दूर होती है। चलिए श्रवण करते हैं दिव्य सूर्य पंजर कवच और भगवान सूर्य से प्रार्थना करते हैं कि हमारे समस्त प्रकार के शत्रु, रोग बाधा, ग्रह बाधा शांत हो जाए। सुनते रहिए। भैरवाच यो देवदेवो भगवान् भास्करो महेशां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघनं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वरम भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामह विष्णुर्नारायणो देवी रणे दैत्यान् जयिष्यति शङ्करः सर्वलोकेषु वासवोऽपि दिवस्पतिः औषधी सहससी देवी शिवोऽहं भैरवेश्वरः मन्त्रान्तकं परं वरम शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी शराजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मी धनारोग्य वृद्धिर्भवति नान्यथा परत्र परमा मुक्तिः देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्रं छन्दयित्युक्तं देवता सविता स्मृति मायाबीजं सरतशक्तिः नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः विनियोग ओमस्य श्रीवज्रपञ्जरकवचस्य ब्रह्मा ऋषिः गायत्री छन्दः श्रीसविता देवता ह्रीं बीजं सह शक्तिः नमः कीलकं सर्वार्थसाधने वज्रपञ्जरकवच पाठे विनियोगः ॐ ब्रह्मा ऋषये नमः शिरसि गायत्रं छन्दसे नमः मुखे श्रीसविता देवतायै नमः हृदि ह्रीं बीजाय नमः गुह्ये सहशक्तये नमः नाभौ नमः कीलकाय नमः पादयोः सर्वार्थसाधने वज्रपञ्जरकवच पाठे विनियोगाय नमः अञ्जलौ ध्यानं रक्ताम्बुजासनमशेषगुणैकसिन्धुं भानुं समस्तजनतामधिपं भजामि पदद्वयाभयवरान् दधतं कराब्जैर्माणिक्यमौलिमरुडाङ्गरुचिं त्रिनेत्रं कवच ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ह्रीं ह्रीं ललाटं मे रां रविः पातु चिन्मयः ह्रीं ह्रीं
ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः खं खं गं घं पातु गण्डौ सूं सुरः सुरपूजितः छं छं जं झं चनासां मे पातुर्याम् अर्यमा प्रभुः ठं ठं डं ढं मुखं पाया यं योगीश्वर पूजितः तं थं दं धं गलं पातु नं नारायण वल्लभः पं फं बं भं मम स्कन्धौ पातु मां महसां निधिः यं रं लं बं भुजौ पातु मूलं सकलनायकः सं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं छः कुच्छिं सदा पातु ग्रहनाथो दिनेश्वरः डं अं डं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं ऊं ऊं ह्रीं ह्रीं नाभिं पातु तपोपः ह्रीं ह्रीं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्यातग्रहेश्वरः खं खं गं घं चं छं जं झं कटिं भानुर्ममावतु ठं ठं डं ढं तं थं दं धं जानुभस्वान् ममावतु पं फं बं भं यं रं लं बं जङ्घे मे व्याद्विभाकरः सं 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 हं लं छः पातु मूलं पादौ त्रयी तनुः डं यं लं नं मं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमोऽग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्यां गुरुरेव मां पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायात् ईशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहिरो मामधस्तां जगत्पतिः प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु निशीथे विस्फुरापतिः सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः रणे राजकुले दूते विवादे शत्रुसङ्कटे सङ्ग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ उत ॐ ऊ ऊ हंसमयः सूर्यो वतान्मां भयात् ह्रां ह्रीं ह्रूं हा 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 हसौ हस हसौ हंसो वतात् सर्वतः सह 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 सतसा नृपात् वनचरात् चौराद्रणात् सङ्कटात् पायन्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौ सर्वदा द्रां द्रीं द्रूं दधनं तथा च तरणिर्भाभैर्भयात् भास्करो रां ह्रीं रूं रूं रविर्ज्वरभयात् कुष्ठाच्च शूलामयात् अं मां बीं महामय भयं मां पातु मार्तण्डको मूलव्याप्ततनुः सदावतु परं हंसः सहस्रांशुमान् फलश्रुति इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं सर्वदेव रहस्यं च मातृका मन्त्रवेष्टितं महारोगभयघनं च पापघनं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वा रविवारे तु इस्सेवा जन्मभे प्रिये अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्येन भूर्जत्वपि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेसूत्रेण रक्तेन श्यामेनावेष्टयेत् ग्रुटीम सौवर्णेनाथ संवेष्ट्य धारयेत् मूर्ध्नि वा भुजे रणेरिपुञ्जयेत् देवी वादेशदशि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कण्ठस्था पुत्रदा देवी उच्छिष्था रोगनाशिनी शिरस्था गुटिका दिव्या
राजलोकवसङ्करी भुजस्था धनदा नित्यं तेजो बुद्धि विवर्धनी वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना कण्ठे साधारयन्नियं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैसा महेश्वरी महास्त्रणीन्द्रमुक्तानि ब्रह्मास्त्रादीन पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी शबिता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेत् यस्त्रयीतनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलं शतावर्त पठेत् वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः नीरोगो यः पठेत् वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी स्रक्सद्यः सूर्यप्रसादतः भक्ताया यः प्रपठेत् देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् ओमिति श्रीरुद्रयामले वज्रपञ्जरकवचं सम्पूर्णम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः भैरवाच यो देवदेवो भगवान् भास्करो महेशां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघनं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वरम भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामह विष्णुर्नारायणो देवी रणे दैत्याञ्जयिष्यति शङ्करः सर्वलोकेषु वाशवोऽपि दिवस्पतिः औषधी सहससी देवी शिवोऽहं भैरवेश्वरः मन्त्रान्तकं परं वरम शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरि शराजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मी धनारोग्य वृद्धिर्भवति नान्यथा परत्र परमा मुक्तिः देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्रं छन्दयित्युक्तं देवता सविता स्मृति मायाबीजं सरतशक्तिः नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः विनियोग ओमस्य श्रीवज्रपञ्जरकवचस्य ब्रह्मा ऋषिः गायत्री छन्दः श्रीसविता देवता ह्रीं बीजं सह शक्तिः नमः कील
कीलकं सर्वार्थ साधने वज्र पंजर कवच पाठे विनियोगः। ओम ब्रह्मारिषये नमः शिरसि गायत्रं छन्दसे नमः मुखे श्रीशवितारेवतायै नमः हृदि ह्रीं बीजाय नमः गुह्ये सहशक्तये नमः नाभौ नमः कीलकाय नमः पादयोः सर्वार्थ साधने वज्र पंजर कवच पाठे विनियोगाय नमः अंजलौ ध्यानं रक्ताम्बुजासनमशेष गुणैक सिन्धुं भानुं समस्त जनतामधिपं भजामि पदद्वयाभयवरान् दधतं कराब्जैर्माणिक्यमौलिमरुडाङ्गरुचिं त्रिनेत्रं कवच ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ह्रीं ह्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः खं खं गं घं पातु गण्डौ सूं सुरः सुरपूजितः छं छं जं झं चनासां मे पातुर्याम् अर्यमा प्रभुः ठं ठं डं ढं मुखं पायायं योगीश्वर पूजितः थं थं दं धं गलं पातु नं नारायण वल्लभः फं फं बं भं मम स्कन्धौ पातु मां महेशां निधिः यं रं लं बं भुजौ पातु मूलं सकलनायकः सं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं छः कुच्छिं सदा पातु ग्रहनाथो दिनेश्वरः डं अं डं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं ऊं ऊं ह्रीं ह्रीं नाभिं पातु तपोपः ह्रीं ह्रीं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्यातग्रहेश्वरः खं खं गं घं चं छं जं झं कटिं भानुर्ममावतु ठं ठं डं ढं तं थं दं धं जानुभस्वान् ममावतु पं फं बं भं यं रं लं बं जङ्घे मे व्याद्विभाकरः सं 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 हं लं छः पातु मूलं पादौ त्रयी तनुः डं यं लं नं मं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमोऽग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्यां गुरुरेव मां पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायात् ईशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहिरो मामधस्तां जगत्पतिः प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु शीते विस्फुरापतिः सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः रणे राजकुले दूते विवादे शत्रुसङ्कटे सङ्ग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ ॐ उत ॐ ऊ ऊ हंसमयः सूर्यो वतान् मां भयात् ह्रां ह्रीं ह्रूं हा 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 हसौ हस हसौ हंसो वतात् सर्वतः सह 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 सतसा नृपात् वनचरात् चौराद्रणात् सङ्कटात् पायन् मां कुलनायकोऽपि शविता ॐ ह्रीं हसौ सर्वदा द्रां द्रीं द्रूं दधनं तथा च तरणिर्भाभैर्भयात् भास्करो रां ह्रीं रूं रूं रविर्ज्वरभयात् कुष्ठाच्च शूलामयात् अं मां बीं महामय भयं मां पातु मार्तण्डको मूलव्याप्ततनुः सदावतु परं हंसः सहस्रांशुमान फलश्रुति इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं सर्वदेव रहस्यं च मातृका मन्त्रवेष्टितं महारोगभयघनं च पाप
पघनं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वा रविवारे तु इस्सेवा जन्मभे प्रिये अष्टगन्धेन दिव्येन क्षुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्येन भूर्जत्वपि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेसूत्रेण रक्तेन श्यामेनावेष्टयेत् ग्रुटीम सौवर्णेनाथ संवेष्ट धारयेत् मूर्ध्नि वा भुजे रणे रिपुञ्जयेत् देवी वादेशदशि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कण्ठस्था पुत्रदा देवी उच्छिस्था रोगनाशिनी शिरस्था गुटिका दिव्या राजलोकवसङ्करी भुजस्था धनदा नित्यं तेजो बुद्धि विवर्धनी बन्ध्या वा काकबन्ध्या वा मृतवत्सा च याङ्गना कण्ठे साधारयन्नियं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैसा महेश्वरी महास्त्रणीन्द्रमुक्तानि ब्रह्मास्त्रादीन पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी शविता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेत् यस्त्रयीतनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलं शतावर्त पठेत् वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः नीरोगो यः पठेत् वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी स्रक्सद्यः सूर्यप्रसादतः भक्ताया यः प्रपठेत् देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् ओमिति श्रीरुद्रयामले वज्रपञ्जरकवचं सम्पूर्णम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः भैरवाच यो देवदेवो भगवान् भास्करो महेशां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघनं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वरम भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामह विष्णुर्नारायणो देवी रणे दैत्यान् जयिष्यति शङ्करः सर्वलोकेषु वाशवोऽपि दिवस्पतिः औषधी सहससी देवी शिवोऽहं भैरवेश्वरः मन्त्रान्तकं परं वरम शवितुः सारमुत्तमं यो धारयेत् भुजे मूर्ध्नि रविवारे महेश्वरी शराजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुलोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मी धनारोग्य वृद्धिर्भवति नान्यथा परत्र परमा मुक्तिः देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्रं छन्दयितुक्तं
त्वं देवता सविता स्मृति माया बीजं सरतशक्तिः नमः कीलकमीश्वरी सर्वार्थ साधने देवी विनियोगः प्रकीर्तितः विनियोग ओमस्य श्री वज्रपञ्जर कवचस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री सविता देवता ह्रीं बीजं सह शक्तिः नमः कीलकं सर्वार्थ साधने वज्रपञ्जर कवच पाठे विनियोगः ॐ ब्रह्मा ऋषये नमः शिरसि गायत्रं छन्दसे नमः मुखे श्रीसविता देवतायै नमः हृदि ह्रीं बीजाय नमः गुह्ये सहशक्तये नमः नाभौ नमः कीलकाय नमः पादयोः सर्वार्थ साधने वज्रपञ्जर कवच पाठे विनियोगाय नमः अञ्जलौ ध्यानं रक्ताम्बुजासनमशेष गुणैक सिन्धुं भानुं समस्त जनतामधिपं भजामि पदद्वयाभयवरान् दधतं कराब्जैर्माणिक्यमौलिमरुडाङ्गरुचिं त्रिनेत्रं कवच ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ह्रीं ह्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः खं खं गं घं पातु गण्डौ सूं सुरः सुरपूजितः छं छं जं झं चनासां मे पातुर्याम् अर्यमा प्रभुः ठं ठं डं ढं मुखं पाया यं योगीश्वर पूजितः थं थं दं धं गलं पातु नं नारायण वल्लभः फं फं बं भं मम स्कन्धौ पातु मां महसां निधिः यं रं लं बं भुजौ पातु मूलं सकलनायकः सं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं छः कुच्छिं सदा पातु ग्रहनाथो दिनेश्वरः डं अं लं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं ऊं ऊं ह्रीं ह्रीं नाभिं पातु तपोपः ह्रीं ह्रीं ऐं ऐं ॐ औं अः लिङ्गं मे व्यातग्रहेश्वरः खं खं गं घं चं छं जं झं कटिं भानुर्ममावतु ठं ठं डं ढं तं थं दं धं जानुभस्वान् ममावतु पं फं बं भं यं रं लं बं जङ्घे मे व्याद्विभाकरः सं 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 हं लं छः पातु मूलं पादौ त्रयी तनुः डं यं लं नं मं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमोऽग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्यां गुरुरेव मां पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायात् ईशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहिरो मामधस्तां जगत्पतिः प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु शीते विस्फुरापतिः सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः रणे राजकुले दूते विवादे शत्रुसङ्कटे सङ्ग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ उत ॐ ऊ हंसमयः सूर्यो वतान्मां भयात् ह्रां ह्रीं ह्रूं हा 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 हसौ हस हसौ हंसो वतात् सर्वतः सह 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 सतसा नृपात् वनचरात् चौराद्रणात् सङ्कटात् पायन्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौ सर्वदा द्रां द्रीं द्रूं दधनं तथा च तरणिर्भाभैर्भयात् भास्करो रां ह्रीं रूं रू रू रूं
रविर्ज्वर भयात् कुष्ठाच्च शूलामयात् अम्मं मां बीबीं महामय भयं मां पातु मार्तण्डको मूलव्याप्ततनुः सदावतु परमहंसः सहस्रांशुमान फलश्रुति इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं शर्वदेवरहस्यं च मातृका मन्त्रवेष्टितं महारोगभयघनं च पापघनं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वा रविवारे तु इस्सेवा जन्मभे प्रिये अष्टगन्धेन दिव्येन क्षुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्येन भूर्जत्वपि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेसूत्रेण रक्तेन श्यामेनावेष्टयेद्ग्रुटीम सौवर्णेनाथ संवेष्ट धारयेत् मूर्ध्नि वा भुजे रणे रिपुञ्जयेद्देवी वादेशदशि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कण्ठस्था पुत्रदा देवी उच्छिष्था रोगनाशिनी शिरस्था गुटिका दिव्या राजलोकवसङ्करी भुजस्था धनदा नित्यं तेजो बुद्धि विवर्धनी बन्ध्या वा काकबन्ध्या वा मृतवत्सा च याङ्गना कण्ठे साधारयन्नियं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैसा महेश्वरी महास्त्रणीन्द्रमुक्तानि ब्रह्मास्त्रादीन पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी शविता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेत् यस्त्रयीतनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलं शतावर्त पठेत् वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः नीरोगो यः पठेत् वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी स्रक्सद्यः सूर्यप्रसादतः भक्ताया यः प्रपठेत् देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् ओमिति श्रीरुद्रयामले श्रीशूरवज्रपञ्जरकवचं सम्पूर्णम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः श्रीभैरवाच यो देवदेवो भगवान् भास्करो महेशां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघनं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वरम भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामह विष्णुर्नारायणो देवी रणे दैत्यान् जयिष्यति शङ्करः सर्वलोकेषु वाशवोऽपि दिवस्पतिः औषधी सहससी देवी शिवोऽहं भैरवेश्वरः मन्त्रान्तकं परं वरम शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी शराजवल्लभो लोके तेजस्वी वै
वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मी धनारोग्य वृद्धिर्भवति नान्यथा परत्र परमा मुक्तिः देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्रं छन्दयित्युक्तं देवता सविता स्मृति मायाबीजं सरतशक्तिः नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः विनियोग ओमस्य श्रीवज्रपञ्जरकवचस्य ब्रह्मा ऋषिः गायत्री छन्दः श्रीसविता देवता ह्रीं बीजं सह शक्तिः नमः कीलकं सर्वार्थसाधने वज्रपञ्जरकवच पाठे विनियोगः ॐ ब्रह्मा ऋषये नमः शिरसि गायत्रं छन्दसे नमः मुखे श्रीसविता देवतायै नमः हृदि ह्रीं बीजाय नमः गुह्ये सह शक्तये नमः नाभौ नमः कीलकाय नमः पादयोः सर्वार्थसाधने वज्रपञ्जरकवच पाठे विनियोगाय नमः अञ्जलौ ध्यानं रक्ताम्बुजासनमशेषगुणैकसिन्धुं भानुं समस्तजनतामधिपं भजामि पदद्वयाभयवरान् दधतं कराब्जैर्माणिक्यमौलिमरुडाङ्गरुचिं त्रिनेत्रं कवच ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ह्रीं ह्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सह सर्वजगदीश्वरः खं खं गं घं पातु गण्डौ सूं सुरः सुरपूजितः छं छं जं झं चनासां मे पातुर्याम् अर्यमा प्रभुः ठं ठं डं ढं मुखं पायायं योगीश्वर पूजितः थं थं दं धं गलं पातु नं नारायण वल्लभः पं फं बं भं मम स्कन्धौ पातु मां महसां निधिः यं रं लं बं भुजौ पातु मूलं सकलनायकः सं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं छः कुच्छिं सदा पातु ग्रहनाथो दिनेश्वरः डं अं णं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं ऊं ऊं ह्रीं ह्रीं नाभिं पातु तपोपः ह्रीं ह्रीं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्यादग्रहेश्वरः खं खं गं घं चं छं जं झं कटिं भानुर्ममावतु ठं ठं डं ढं तं थं दं धं जानुभस्वान् ममावतु पं फं बं भं यं रं लं बं जङ्घे मे व्याद्विभाकरः सं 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 हं लं छः पातु मूलं पादौ त्रयी तनुः डं यं लं नं मं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमोऽग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्यां गुरुरेव मां पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायात् ईशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहिरो मामधस्तां जगत्पतिः प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु निशीथे विस्फुरापतिः सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः रणे राजकुले दूते विवादे शत्रुसङ्कटे सङ्ग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ ॐ उत ॐ ऊ
हंसमयः सूर्यो वतान्मां भयात् ह्रां ह्रीं ह्रूं हा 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 हसौ हस हसौ हंसो वतात् सर्वतः सह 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 सतसा नृपात् वनचरात् चौराद्रणात् सङ्कटात् पायन्मां कुलनायकोऽपि शविता ॐ ह्रीं हसौ सर्वदा द्रां द्रीं द्रूं दधनं तथा च तरणिरभाभैर्भयात् भास्करो रां ह्रीं रूं रूं रविर्ज्वरभयात् कुष्ठाच्च शूलामयात् अम्मं मां बीं महामय भयं मां पातु मार्तण्डको मूलव्याप्ततनुः सदावतु परमहंसः सहस्रांशुमान फलश्रुति इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं सर्वदेव रहस्यं च मातृका मन्त्रवेष्टितं महारोगभयघनं च पापघनं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वा रविवारे तु इस्सेवा जन्मभे प्रिये अष्टगन्धेन दिव्येन क्षुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्येन भूर्जत्वपि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेसूत्रेण रक्तेन श्यामेनावेष्टयेत् ग्रुटीम सौवर्णेनाथ संवेष्ट धारयेत् मूर्ध्नि वा भुजे रणे रिपुञ्जयेत् देवी वादेशदशि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कण्ठस्था पुत्रदा देवी उच्छिष्ठा रोगनाशिनी शिरस्था गुटिका दिव्या राजलोकवसङ्करी भुजस्था धनदा नित्यं तेजो बुद्धि विवर्धनी बन्ध्या वा काकबन्ध्या वा मृतवत्सा च याङ्गना कण्ठे साधारयन्नियं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैसा महेश्वरी महास्त्रणीन्द्रमुक्तानि ब्रह्मास्त्रादीन पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी शविता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेत् यस्त्रयीतनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलं शतावर्त पठेत् वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः नीरोगो यः पठेत् वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी स्रक्सद्यः सूर्यप्रसादतः भक्ताया यः प्रपठेत् देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् ओमिति श्रीरुद्रयामले वज्रपञ्जरकवचं सम्पूर्णम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः भैरवाच यो देवदेवो भगवान् भास्करो महेशां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघनं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वरम भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामह विष्णुर्नारायणो देवी
रणे दैत्याञ्जयिष्यति शङ्करः सर्वलोकेषु वाशवोऽपि दिवस्पतिः औषधी सहससी देवी शिवोऽहं भैरवेश्वरः मन्त्रान्तकं परं वरम शवितुः सारमुत्तमम् यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरि शराजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुलोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मी धनारोग्य वृद्धिर्भवति नान्यथा परत्र परमा मुक्तिः देवानामपि दुर्लभा कवचस्यास्य देवेशि मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्रं छन्दयित्युक्तं देवता सविता स्मृति मायाबीजं सरतशक्तिः नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः विनियोग ओमस्य श्रीवज्रपञ्जरकवचस्य ब्रह्मा ऋषिः गायत्री छन्दः श्रीसविता देवता ह्रीं बीजं सह शक्तिः नमः कीलकं सर्वार्थसाधने वज्रपञ्जरकवच पाठे विनियोगः ॐ ब्रह्मा ऋषये नमः शिरसि गायत्रं छन्दसे नमः मुखे श्रीसविता देवतायै नमः हृदि ह्रीं बीजाय नमः गुह्ये सहशक्तये नमः नाभौ नमः कीलकाय नमः पादयोः सर्वार्थसाधने वज्रपञ्जरकवच पाठे विनियोगाय नमः अञ्जलौ ध्यानं रक्ताम्बुजासनमशेषगुणैकसिन्धुं भानुं समस्तजनतामधिपं भजामि पदद्वयाभयवरान् दधतं कराब्जैर्माणिक्यमौलिमरुडाङ्गरुचिं त्रिनेत्रं कवच ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ॐ ह्रीं ह्रीं ललाटं मेधां रविः पातु चिन्मयः ह्रीं ह्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः खं खं गं घं पातु गण्डौ सूं सुरः सुरपूजितः छं छं जं झं चनासां मे पातुर्याम् अर्यमा प्रभुः ठं ठं डं ढं मुखं पायायं योगीश्वर पूजितः तं थं दं धं गलं पातु नं नारायण वल्लभः पं फं बं भं मम स्कन्धौ पातु मां महसां निधिः यं रं लं बं भुजौ पातु मूलं सकलनायकः सं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं छः कुच्छिं सदा पातु ग्रहनाथो दिनेश्वरः जं अं रं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं ऊं ऊं ह्रीं ह्रीं नाभिं पातु तपोपः ह्रीं ह्रीं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्यातग्रहेश्वरः खं खं गं घं चं छं जं झं कटिं भानुर्ममावतु ठं ठं डं ढं तं थं दं धं जानुभस्वान् ममावतु पं फं बं भं यं रं लं बं जङ्घे मे व्याद्विभाकरः सं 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 हं लं छः पातु मूलं पादौ त्रयी तनुः डं यं लं नं मं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमोऽग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्यां गुरुरेव मां पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायात् ईशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहिरो मामधस्तां जगत्पतिः प्रभाते
भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु निशीथे विस्फुरापतिः सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः रणे राजकुले दूते विवादे शत्रुसङ्कटे सङ्ग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ ॐ उत ॐ ऊ हंसमयः सूर्यो बतान्मां भयात् ह्रां ह्रीं ह्रूं हा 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 हसौ हस हसौ हंसो बतात् सर्वतः सह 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 सतसा नृपात् वनचरात् चौराद्रणात् सङ्कटात् पायन्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौ सर्वदा द्रां द्रीं द्रूं दधनं तथा च तरणिर्भाभैर्भयात् भास्करो रां ह्रीं रूं रूं रविर्ज्वरभयात् कुष्ठाच्च शूलामयात् अम्मं मां बीं महामय भयं मां पातु मार्तण्डको मूलव्याप्ततनुः सदावतु परं हंसः सहस्रांशुमान फलश्रुति इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं सर्वदेव रहस्यं च मातृका मन्त्रवेष्टितं महारोगभयघनं च पापघनं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वा रविवारे तु इस्सेवा जन्मभे प्रिये अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्येन भूर्जत्वपि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेसूत्रेण रक्तेन श्यामेनावेष्टयेत् ग्रुटीम सौवर्णेनाथ संवेष्ट धारयेत् मूर्ध्नि वा भुजे रणे रिपुञ्जयेत् देवी वादेशदशि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कण्ठस्था पुत्रदा देवी उच्छिष्ठा रोगनाशिनी शिरस्था गुटिका दिव्या राजलोकवसङ्करी भुजस्था धनदा नित्यं तेजो बुद्धि विवर्धनी वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना कण्ठे साधारयन्नियं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैसा महेश्वरी महास्त्रणीन्द्रमुक्तानि ब्रह्मास्त्रादीन पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी सविता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेत् यस्त्रयीतनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलं शतावर्त पठेत् वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः नीरोगो यः पठेत् वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी स्रक्सद्यः सूर्यप्रसादतः भक्ताया यः प्रपठेत् देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् ओमिति श्रीरुद्रयामले वज्रपञ्जरकवचं सम्पूर्णम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः भैरवाच यो देवदेवो भगवान् भास्करो महेशां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं
सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघनं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वरम भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामह विष्णुर्नारायणो देवी रणे दैत्याञ्जयिष्यति शङ्करः सर्वलोकेषु वाशवोऽपि दिवस्पतिः औषधी सहससी देवी शिवोऽहं भैरवेश्वरः मन्त्रान्तकं परं वरम शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरि शराजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मी धनारोग्य वृद्धिर्भवति नान्यथा परत्र परमा मुक्तिः देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्रं छन्दयित्युक्त्वं देवता सविता स्मृति मायाबीजं सरतशक्तिः नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः विनियोग ओमस्य श्रीवज्रपञ्जरकवचस्य ब्रह्मा ऋषिः गायत्री छन्दः श्रीसविता देवता ह्रीं बीजं सह शक्तिः नमः कीलकं सर्वार्थसाधने वज्रपञ्जरकवच पाठे विनियोगः ॐ ब्रह्मा ऋषये नमः शिरसि गायत्रं छन्दसे नमः मुखे श्रीसविता देवतायै नमः हृदि ह्रीं बीजाय नमः गुह्ये सहशक्तये नमः नाभौ नमः कीलकाय नमः पादयोः सर्वार्थसाधने वज्रपञ्जरकवच पाठे विनियोगाय नमः अञ्जलौ ध्यानं रक्ताम्बुजासनमशेषगुणैकसिन्धुं भानुं समस्तजनतामधिपं भजामि पदद्वयाभयवरान् दधतं कराब्जैर्माणिक्यमौलिमरुडाङ्गरुचिं त्रिनेत्रं कवच ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ह्रीं ह्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः खं खं गं घं पातु गण्डौ सूं सुरः सुरपूजितः छं छं जं झं चनासां मे पातुर्याम् अर्यमा प्रभुः ठं ठं डं ढं मुखं पायायं योगीश्वर पूजितः तं थं दं धं गलं पातु नं नारायण वल्लभः बं फं बं भं मम स्कन्धौ पातु मां महेशां निधिः यं रं लं बं भुजौ पातु मूलं सकलनायकः सं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं छः कुच्छिं सदा पातु ग्रहनाथो दिनेश्वरः जं अं णं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं ऊं ऊं ह्रीं ह्रीं नाभिं पातु तपोपः ह्रीं ह्रीं ऐं
ऐं ॐ औमं अः लिङ्गं मेऽव्यादग्रहेश्वरः खं खं गं घं चं छं जं झं कटिं भानुर्ममावतु ठं ठं डं ढं तं थं दं धं जानुभस्वान्ममावतु पं फं बं भं यं रं लं बं जङ्घे मेऽव्याद्विभाकरः सं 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 हं लं छः पातु मूलं पादौ त्रयी तनुः डं यं लं नं मं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमोऽग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्यां गुरुरेव मां पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायात् ईशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहिरो मामधस्तां जगत्पतिः प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु निशीथे विस्फुरापतिः सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः रणे राजकुले दूते विवादे शत्रुसङ्कटे सङ्ग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ ॐ उत ॐ ऊ ऊ हंसमयः सूर्यो वतान्मां भयात् ह्रां ह्रीं ह्रूं हा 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 हसौ हस हसौ हंसो वतात् सर्वतः सह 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 सतसा नृपात् वनचरात् चौराद्रणात् सङ्कटात् पायन्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौ सर्वदा द्रां द्रीं द्रूं दधनं तथा च तरणिरभाभैर्भयात् भास्करो रां ह्रीं रूं रूं रविर्ज्वरभयात् कुष्ठाच्च शूलामयात् अम्मं मां बीं महामय भयं मां पातु मार्तण्डको मूलव्याप्ततनुः सदावतु परं हंसः सहस्रांशुमान फलश्रुति इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं सर्वदेव रहस्यं च मातृका मन्त्रवेष्टितं महारोगभयघनं च पापघनं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वा रविवारे तु इस्सेवा जन्मभे प्रिये अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्येन भूर्जत्वपि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेसूत्रेण रक्तेन श्यामेनावेष्टयेत् ग्रुटीम सौवर्णेनाथ संवेष्ट्य धारयेत् मूर्ध्नि वा भुजे रणे रिपुञ्जयेत् देवी वादेशदशि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कण्ठस्था पुत्रदा देवी उच्छिष्ठा रोगनाशिनी शिरस्था गुटिका दिव्या राजलोकवसङ्करी भुजस्था धनदा नित्यं तेजो बुद्धि विवर्धनी वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना कण्ठे साधारयन्नियं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैसा महेश्वरी महास्त्रणीन्द्रमुक्तानि ब्रह्मास्त्रादीन पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी सविता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेत् यस्त्रयी तनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलं शतावर्त पठेत् वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः नीरोगो यः पठेत् वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी स्रक्सद्यः सूर्यप्रसादतः भक्ताया यः प्रपठेत् देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् ओमिति श्रीरुद्रयामले श्रीशूरवज्रपञ्जरकवचं सम्पूर्णम्।
ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। भैरवाच यो देवदेवो भगवान् भास्करो महेशां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघनं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वरम भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामह विष्णुर्नारायणो देवी रणे दैत्याञ्जयिष्यति शङ्करः सर्वलोकेषु वासवोऽपि दिवस्पतिः औषधी सहससी देवी शिवोऽहं भैरवेश्वरः मन्त्रान्तकं परं वरम शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी शराजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मी धनारोग्य वृद्धिर्भवति नान्यथा परत्र परमा मुक्तिः देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्रं छन्दयित्युक्तं देवता सविता स्मृति मायाबीजं सरतशक्तिः नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः विनियोग ओमस्य श्रीवज्रपञ्जरकवचस्य ब्रह्मा ऋषिः गायत्री छन्दः श्रीसविता देवता ह्रीं बीजं सह शक्तिः नमः कीलकं सर्वार्थसाधने वज्रपञ्जरकवच पाठे विनियोगः ॐ ब्रह्मा ऋषये नमः शिरसि गायत्रं छन्दसे नमः मुखे श्रीसविता देवतायै नमः हृदि ह्रीं बीजाय नमः गुह्ये सहशक्तये नमः नाभौ नमः कीलकाय नमः पादयोः सर्वार्थसाधने वज्रपञ्जरकवच पाठे विनियोगाय नमः अञ्जलौ ध्यानं रक्ताम्बुजासनमशेषगुणैकसिन्धुं भानुं समस्तजनतामधिपं भजामि पदद्वयाभयवरान् दधतं कराब्जैर्माणिक्यमौलिमरुडाङ्गरुचिं त्रिनेत्रं कवच ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ह्रीं ह्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः गं खं गं घं पातु गण्डौ सूं सुरः सुरपूजितः चं छं जं झं चनासां मे पातुर्याम् अर्यमा प्रभुः टं ठं डं ढं मुखं पायायं योगीश्वरपूजितः तं थं दं धं गलं पातु नं नारायणवल्लभः
फं फं बं भं मम स्कन्धौ पातु मां महसां निधिः यं रं लं बं भुजौ पातु मूलं सकलनायकः सं सं संहं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं छः कुच्छिं सदा पातु ग्रहनाथो दिनेश्वरः डं अं डं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं ऊं ऊं ह्रीं ह्रीं नाभिं पातु तपोपः ह्रीं ह्रीं ऐं ऐं ॐ औं अः लिङ्गं मे व्यातग्रहेश्वरः खं खं गं घं चं छं जं झं कटिं भानुर्ममावतु ठं ठं डं ढं तं थं दं धं जानुभस्वान् ममावतु पं फं बं भं यं रं लं बं जङ्घे मे व्याद्विभाकरः सं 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 हं लं छः पातु मूलं पादौ त्रयी तनुः डं यं लं नं मं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमोऽग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्यां गुरुरेव मां पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायात् ईशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहिरो मामधस्तां जगत्पतिः प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु शीते विस्फुरापतिः शरवत्र शरवदा सूर्यः पातु मां चक्रनायकः रणे राजकुले दूते विवादे शत्रुसङ्कटे सङ्ग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ उत ॐ ऊ ऊ हंसमयः सूर्यो वतान्मां भयात् ह्रां ह्रीं ह्रूं हा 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 हसौ हस हसौ हंसो वतात् सर्वतः सह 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 सतसा नृपात् वनचरात् चौरात् द्रणात् सङ्कटात् पायन्मां कुलनायकोऽपि शविता ॐ ह्रीं हसौ सर्वदा द्रां द्रीं द्रूं दधनं तथा च तरणिर्भाभैर्भयात् भास्करो रां ह्रीं रूं रूं रविर्ज्वरभयात् कुष्ठाच्च शूलामयात् अम्मं मां बीं महामय भयं मां पातु मार्तण्डको मूलव्याप्ततनुः सदावतु परं हंसः सहस्रांशुमान फलश्रुति इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं शर्वदेव रहस्यं च मातृका मन्त्रवेष्टितं महारोगभयघनं च पापघनं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वा रविवारे तु इस्सेवा जन्मभे प्रिये अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्येन भूर्जत्वपि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेसूत्रेण रक्तेन श्यामेनावेष्टयेद्ग्रुटीम सौवर्णेनाथ संवेष्ट धारयेत् मूर्ध्नि वा भुजे रणे रिपुञ्जयेद्देवी वादेशदशि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कण्ठस्था पुत्रदा देवी उच्छिष्ठा रोगनाशिनी शिरस्था गुटिका दिव्या राजलोकवसङ्करी भुजस्था धनदा नित्यं तेजो बुद्धि विवर्धनी बन्ध्या वा काकबन्ध्या वा मृतवत्सा च याङ्गना कण्ठे साधारयन्नियं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैसा महेश्वरी महास्त्रणीन्द्रमुक्तानि ब्रह्मास्त्रादीन पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो
महादेवी शबिता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेत् यस्त्रयीतनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलं शतावर्त पठेत् वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः नीरोगो यः पठेत् वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी स्रक्सद्यः सूर्यप्रसादतः भक्ताया यः प्रपठेत् देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् ओमिति श्रीरुद्रयामले वज्रपञ्जरकवचं सम्पूर्णम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः भैरवाच यो देवदेवो भगवान् भास्करो महेशां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघनं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वरम भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामह विष्णुर्नारायणो देवी रणे दैत्याञ्जयिष्यति शङ्करः सर्वलोकेषु वाशवोऽपि दिवस्पतिः औषधी सहससी देवी शिवोऽहं भैरवेश्वरः मन्त्रान्तकं परं वरम शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरि शराजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुनोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मी धनारोग्य वृद्धिर्भवति नान्यथा परत्र परमा मुक्तिः देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्रं छन्दयित्युक्तं देवता सविता स्मृति मायाबीजं सरतशक्तिः नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः विनियोग ओमस्य श्रीवज्रपञ्जरकवचस्य ब्रह्मा ऋषिः गायत्री छन्दः श्रीसविता देवता ह्रीं बीजं सह शक्तिः नमः कीलकं सर्वार्थसाधने वज्रपञ्जरकवच पाठे विनियोगः ॐ ब्रह्मा ऋषये नमः शिरसि गायत्रं छन्दसे नमः मुखे श्रीसविता देवतायै नमः हृदि ह्रीं बीजाय नमः गुह्ये सहशक्तये नमः नाभौ नमः कीलकाय नमः पादयोः सर्वार्थसाधने वज्रपञ्जरकवच पाठे विनियोगाय नमः अञ्जलौ ध्यानं रक्ताम्बुजासनमशेषगुणैकसिन्धुं भानुं समस्तजनतामधिपं भजामि पदद्वयाभयवरान् दधतं कराब्जैर्माणिक्यमौलिमरुडाङ्गरुचिं त्रिनेत्रं कवच ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ॐ ह्रीं
ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ह्रीं ह्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः खं खं गं घं पातु गण्डौ सूं सुरः सुरपूजितः छं छं जं झं चनासां मे पातुर्याम् अर्यमा प्रभुः ठं ठं डं ढं मुखं पाया यं योगीश्वरपूजितः थं थं दं धं गलं पातु नं नारायणवल्लभः फं फं बं भं मम स्कन्धौ पातु मां महसां निधिः यं रं लं बं भुजौ पातु मूलं सकलनायकः सं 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 हं पातु बक्षो मूलमन्त्रमयो ध्रुवः लं छः कुच्छिं सदा पातु ग्रहनाथो दिनेश्वरः डं अं लं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं ऊं ऊं ह्रीं ह्रीं नाभिं पातु तपोपः ह्रीं ह्रीं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्यातग्रहेश्वरः खं खं गं घं चं छं जं झं कटिं भानुर्ममावतु ठं ठं डं ढं तं थं दं धं जानुभस्वान् ममावतु पं फं बं भं यं रं लं बं जङ्घे मे व्याद्विभाकरः सं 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 हं लं छः पातु मूलं पादौ त्रयी तनुः डं यं लं नं मं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमोऽग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्यां गुरुरेव मां पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायात् ईशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहिरो मामधस्तां जगत्पतिः प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु निशीथे विस्फुरापतिः सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः रणे राजकुले दूते विवादे शत्रुसङ्कटे सङ्ग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ उत ॐ ऊ हंसमयः सूर्यो वतान्मां भयात् ह्रां ह्रीं ह्रूं हा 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 हसौ हस हसौ हंसो वतात् सर्वतः सह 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 सतसा नृपात् वनचरात् चौरात् द्रणात् सङ्कटात् पायन्मां कुलनायकोऽपि शविता ॐ ह्रीं हसौ सर्वदा द्रां द्रीं द्रूं दधनं तथा च तरणिर्भाभैर्भयात् भास्करो रां ह्रीं रूं रूं रविर्ज्वरभयात् कुष्ठाच्च शूलामयात् अं मां बीं महामय भयं मां पातु मार्तण्डको मूलव्याप्ततनुः सदावतु परं हंसः सहस्रांशुमान फलश्रुति इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं सर्वदेव रहस्यं च मातृका मन्त्रवेष्टितं महारोगभयघनं च पापघनं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वा रविवारे तु इस्सेवा जन्मभे प्रिये अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्येन भूर्जत्वपि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेसूत्रेण रक्तेन श्यामेनावेष्टयेत् ग्रुटीम सौवर्णेनाथ संवेष्ट धारयेत् मूर्ध्नि वा भुजे रणे रिपुञ्जयेत् देवी वादेशदशि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कण्ठस्था पुत्रदा देवी उच्छिष्था रोगनाशिनी शिरस्था गुटिका दिव्या राजलोकवसङ्करी भुजस्था धनदा नित्यं तेजो
बुद्धिविवर्धनी बन्ध्या वा काकबन्ध्या वा मृतवत्सा च याङ्गना कण्ठे साधारयन्नियं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं पुटिकैसा महेश्वरी महास्त्रणीन्द्रमुक्तानि ब्रह्मास्त्रादीन पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी शबिता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेत् यस्त्रयीतनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलं शतावर्त पठेत् वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः नीरोगो यः पठेत् वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी स्रक्सत्यः सूर्यप्रसादतः भक्ताया यः प्रपठेत् देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् ओमिति श्रीरुद्रयामले वज्रपञ्जरकवचं सम्पूर्णम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः श्रीभैरवाच यो देवदेवो भगवान् भास्करो महेशां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिधं सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकं सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणं सर्वशत्रुसमूहघनं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वरम भैरवानननिर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं धारणादस्य देवेशी ब्रह्मालोकपितामह विष्णुर्नारायणो देवी रणे दैत्याञ्जयिष्यति शङ्करः सर्वलोकेषु वाशवोऽपि दिवस्पतिः औषधी सहससी देवी शिवोऽहं भैरवेश्वरः मन्त्रान्तकं परं वरम शवितुः सारमुत्तमं यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी शराजवल्लभो लोके तेजस्वी वैरिमर्दनः बहुलोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मी धनारोग्य वृद्धिर्भवति नान्यथा परत्र परमा मुक्तिः देवानामपि दुर्लभा कवचस्यास्य देवेशी मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः गायत्रं छन्दयित्युक्तं देवता सविता स्मृति मायाबीजं सरतशक्तिः नमः कीलकमीश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः विनियोग ओमस्य श्रीवज्रपञ्जरकवचस्य ब्रह्मा ऋषिः गायत्री छन्दः श्रीसविता देवता ह्रीं बीजं सह शक्तिः नमः कीलकं सर्वार्थसाधने वज्रपञ्जरकवच पाठे विनियोगः ॐ ब्रह्मा ऋषये नमः शिरसि गायत्रं छन्दसे नमः मुखे श्रीसविता देवतायै नमः हृदि ह्रीं बीजाय नमः गुह्ये सहशक्तये नमः नाभौ नमः कीलकाय नमः पादयोः सर्वार्थसाधने वज्रपञ्जरकवच पाठे विनियोगाय नमः अञ्जलौ
ध्यानं रक्ताम्बुजासनमशेषगुणैकसिन्धुं भानुं समस्तजनतामधिपं भजामि पदद्वयाभयवरान् दधतं कराब्जैर्माणिक्यमौलिमरुडाङ्गरुचिं त्रिनेत्रं कवच ॐ अं आं इं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ॐ ह्रीं ह्रीं ललाटं मे ह्रां रविः पातु चिन्मयः ह्रीं ह्रीं ऐं ऐं पातु नेत्रे ह्रीं ममारुणसारथिः ॐ औं अं अः श्रुति पातु सः सर्वजगदीश्वरः खं खं गं घं पातु गण्डौ सूं सुरः सुरपूजितः छं छं जं झं चनासां मे पातुर्याम् अर्यमा प्रभुः ठं ठं डं ढं मुखं पायात् यं योगीश्वरपूजितः थं थं दं धं गलं पातु नं नारायणवल्लभः फं फं बं भं मम स्कन्धौ पातु मां महसां निधिः यं रं लं बं भुजौ पातु मूलं सकलनायकः सं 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 हं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं छः कुच्छिं सदा पातु ग्रहनाथो दिनेश्वरः डम् अं णं नं मं मे पातु पृष्ठं दिवसनायकः अं आं इं ईं ऊं ऊं ह्रीं ह्रीं नाभिं पातु तपोपः ह्रीं ह्रीं ऐं ऐं ॐ औं अं अः लिङ्गं मे व्यादग्रहेश्वरः खं खं गं घं चं छं जं झं कटिं भानुर्ममावतु ठं ठं डं ढं तं थं दं धं जानुभस्वान् ममावतु पं फं बं भं यं रं लं बं जङ्घे मे व्याद्विभाकरः सं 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 हं लं छः पातु मूलं पादौ त्रयी तनुः डं यं लं नं मं मे पातु सविता सकलं वपुः सोमः पूर्वे च मां पातु भौमोऽग्नौ मां सदावतु बुधो मां दक्षिणे पातु नैऋत्यां गुरुरेव मां पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पायात् ईशान्यां मां शिखी तथा ऊर्ध्वं मां पातु मिहिरो मामधस्तां जगत्पतिः प्रभाते भास्करः पातु मध्याह्ने मां दिनेश्वरः सायं वेदप्रियः पातु शीते विस्फुरापतिः सर्वत्र सर्वदा सूर्यः पातु मां चक्रनायकः रणे राजकुले दूते विवादे शत्रुसङ्कटे संग्रामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ ॐ उत ॐ ऊ ऊ हंसमयः सूर्यो वतान्मां भयात् ह्रां ह्रीं ह्रूं हा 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 हसौ हस हसौ हंसो वतात् सर्वतः सह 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 सतसा नृपात् वनचरात् चौराद्रणात् सङ्कटात् पायन्मां कुलनायकोऽपि सविता ॐ ह्रीं हसौ सर्वदा द्रां द्रीं द्रूं दधनं तथा च तरणिर्भाभैर्भयात् भास्करो रां ह्रीं रूं रूं रविर्ज्वरभयात् कुष्ठाच्च शूलामयात् अम्मं मां बीं महामय भयं मां पातु मार्तण्डको मूलव्याप्ततनुः सदावतु परमहंसः सहस्रांशुमान फलश्रुति इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधं सर्वदेव रहस्यं च मातृका मन्त्रवेष्टितं महारोगभयघनं च पापघनं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वा रविवारे तु इस्सेवा जन्मभे प्रिये अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्येन भूर्जत्वपि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेसूत्रेण रक्तेन श्यामेनावे
वेष्टयेद्ग्रुटीम सौवर्णेनाथ संवेष्ट धारयेत् मूर्ध्नि वा भुजे रणे रिपुञ्जयेद्देवी वादेशदशि जेष्यति राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत् कण्ठस्था पुत्रदा देवी उच्छिष्था रोगनाशिनी शिरस्था गुटिका दिव्या राजलोकवशङ्करी भुजस्था धनदा नित्यं तेजो बुद्धि विवर्धनी वन्द्या वा काकवन्द्या वा मृतवत्सा च याङ्गना कण्ठे साधारयन्नियं बहुपुत्रा प्रजायते यस्य देहे भवेन्नित्यं गुटिकैषा महेश्वरी महास्त्रणीन्द्रमुक्तानि ब्रह्मास्त्रादीन पार्वती तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी शविता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेत् यस्त्रयीतनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलं शतावर्त पठेत् वर्म सप्तम्यां रविवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः नीरोगो यः पठेत् वर्म दरिद्रो वज्रपञ्जरं लक्ष्मीवाञ्जायते देवी स्रक्सद्यः सूर्यप्रसादतः भक्ताया यः प्रपठेत् देवी कवचं प्रत्यहं प्रिये इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात् ओमिति श्रीरुद्रयामले वज्रपञ्जरकवचं सम्पूर्णम् ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः।